इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः पुरुषोत्तम शर्मा। आदौ मुख्य वार्ताः। सप्तराज्यानां त्रयोदश विधानसभाषणेषु कांग्रेस तृणमूल कांग्रेस दलाभ्यां चत्वारि आसनानि, भाजपा दलेन द्वे आसने, आम आदमी डीएमके प्रत्येकं दलाभ्यां च एकं आसनं विजितम्। केन्द्रीय गृहमन्त्रिणा अमित शाहेन उक्तं यत् प्रशासनं देशस्य सीमावर्ती ग्रामाणां सर्वांगीण विकासाय प्रतिबद्धं अस्ति। ऐषमः वित्तवर्षे प्रत्यक्ष कर ग्रहणे 19% वृद्धिः संजाता। आयकर विभागेन वर्तमान वित्तवर्षाय प्रत्यक्ष कर रूपेण 45,000+ 6,00,000 कोटि रूप्यकाणि एकत्रितानि। मुख्य न्यायाधीशः डीवाई चंद्रचूड़ः अवोचत् यत् विधेः अध्ययनं भारतस्य क्षेत्रीय भाषासु अपि भवेत्। ऐषमः वित्तवर्षे आयकर संग्रहणे 19% वृद्धि संजाता। अपि च लंदन नगरे विंबल्डन टेनिस प्रतियोगितायाः महिला एकल अंतिम चक्रे अद्य सायंकाले जस्मिन पवलिनी इत्यस्य स्पर्धा बारबोरा क्रीजिकोया सह भविष्यति। वार्ताः विशदीकृत्य। सप्तदश राज्यानां त्रयोदश विधानसभासनानां उपनिर्वाचनस्य परिणामः उद्घोषितः। इदानीं यावत् 11 आसनानां परिणामः आगतः। कांग्रेस दलेन 4 आसनानि, तृणमूल कांग्रेस दलाभ्यां 3 आसनानि च विजितानि। पंजाबे आम आदमी पार्टी दलेन जालंधर पश्चिम विधानसभासने विजयोधिगतः। हिमाचल प्रदेशे कांग्रेस दलेन 2 आसने, भाजपा दलेन च 1 आसनं विजितम्। पश्चिम बंगाले तृणमूल कांग्रेस दलेन 3 आसनानि विजितानि। अन्येषु राज्येषु अपि परिणामोद्घोषणा अद्यैव भविष्यति। केन्द्रीय गृहमन्त्रिणा अमितशाहेन अद्य राजधान्यां नवदिल्ल्यां वैब्रेंट विलेज कार्यक्रमस्य कार्यान्वयनस्य समीक्षायै उच्चस्तरीयोपवेशनस्य अध्यक्षता कृता। अत्रावसरे गृहमन्त्री अवोचत् यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे प्रशासनं देशस्य सीमावर्ती ग्रामाणां सर्वांगीण विकासाय प्रतिबद्धमस्ति। अमुना स्थानीय निवासिभ्यः वृत्तेः अवसरप्रदानं, सीमावर्ती ग्रामेभ्यः पलायनं वारयितुं च सहभागिता संवर्धनं सबलं प्रतिपादितम्। गृहमन्त्रिणा उक्तं यत् सीमावर्ती ग्रामान् निकषा नियुक्तैः केन्द्रीय सशस्त्र आरक्षिबलेन, सैन्यबलेन च सहकारी समितीनां साहाय्येन स्थानीय कृषि हस्तशिल्पोत्पादानां च क्रयं विधाय तेभ्यः प्रोत्साहनं प्रदातव्यम्। अपि च उक्तं यत् स्थानीय निवासिभ्यः अपि सैन्यबलेभ्यः विद्यमानानां स्वास्थ्य सौविध्यानां लाभः प्रदातव्यः। अस्मिन् उपवेशने केन्द्रीय गृहसचिवः अजय भल्ला, मन्त्रालयस्य अन्ये अधिकारिणश्च उपस्थिताः आसन्। अवधेयं यत् वाइब्रेंट विलेज इति कार्यक्रमस्य अन्तर्गतं अरुणाचल, हिमाचल, सिक्किम, लद्दाख, उत्तराखण्ड राज्यानां 19 जनपदानां 47 प्रखण्डानां चयनित ग्रामाणां व्यापक विकासाय केंद्र प्रायोजिता योजना विद्यते। सर्वोच्च न्यायालयस्य मुख्य न्यायाधीशः डीवाई चंद्रचूड़ः अवोचत् यत् यदि विधेः सिद्धान्ताः सामान्य जनेभ्यः सरल शब्देषु नैवोपलप्स्यन्ते तर्हि विधेः कार्यक्षेत्रे विधिशिक्षायां च नैयून्यं वर्तते। असौ अद्य लखनऊ नगरे डॉक्टर राम मनोहर लोहिया राष्ट्रीय विधि विश्वविद्यालयस्य दीक्षांत समारोहं संबोधयति स्म। अत्रावसरे मुख्य न्यायाधीशेन क्षेत्रीय भाषासु विधेः शिक्षा प्रदानस्य आवश्यकता सबलं प्रतिपादिता। आयकर विभागेन वर्तमान वित्त वर्षाय प्रत्यक्ष कर रूपेण 45,000+ 6,00,000 कोटि रूप्यकाणि एकत्रितानि। ऐषमः वित्तवर्षे आयकर संग्रहणे 19% वृद्धिः संजाता। अस्य मासस्य 11 दिनांकं यावत् 2,97,000+ 7,000 कोटि रूप्यकाणि च आयकरदातृभ्यः प्रत्यावर्तितानि। अवधेयं यत् अस्य मासस्य 31 दिनांकः आयकर प्रदानाय अन्तिमो अवधिः वर्तते। संस्कृतवार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते।
सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमंत्री नरेंद्र मोदी अद्य मुंबय्याः गोरेगांव क्षेत्रस्य इंजीनियरिंग सर्विस कंपनी इत्यस्मिन् प्रदर्शनी केन्द्रे 400 कोट्यधिक 29,000 रूप्यकाणां मार्ग रेल जलपोत स्थानक परियोजनाः राष्ट्राय समर्पयिष्यति, आधारशिलां च स्थापयिष्यति। श्री मोदी भारतीय समाचार सेवा सचिवालये INS इत्यस्य स्तंभस्यापि उद्घाटनं सायं विधास्यति। स्वास्थ्य मंत्री जगत प्रकाश नड्डा अवोचत यत् आयुष्मान भारत प्रधानमंत्री जन आरोग्य योजना अथ च आयुष्मान भारत डिजिटल मिशन योजनाः इच्छितान् उद्देश्यान् सफलतापूर्वकं पूरयन्ति। गतदिने नवदिल्ल्यां राष्ट्रीय स्वास्थ्य प्राधिकरणस्य वरिष्ठाधिकारिभिः सह स्वास्थ्य मंत्रिणा एतासां योजनानां समीक्षा कृता। एकस्मिन् सामाजिक संचार पटले स्वास्थ्य मंत्रिणा उक्तं यत् इदानीं यावत् 34 कोट्यधिकानि आयुष्मान पत्राणि जनेभ्यः प्रदत्तानि। एतेषु 7 कोट्यधिकपत्राणां माध्यमेन चिकित्सालयेषु प्रवेशस्य सौविध्यं प्रदातव्यम्। अस्मिन् वर्षे भारतदेशः नवम्बर मासस्य 20 दिनांकतः 24 दिनांकं यावत् गोवाराज्ये प्रथम विश्व दृश्य श्रव्य मनोरंजन शिखर सम्मेलन वेब्स इत्यस्य आयोजनं करिष्यति। अद्य नवदिल्ल्यां गोवाराज्यस्य मुख्यमंत्री प्रमोद सावंतः अवादीत् यत् भारतदेशः विश्वस्य बृहत् चलचित्र निर्मातृ देशानां श्रेण्यां वर्तते। तेन एतदपि प्रोक्तं यत् वेब्स इति सम्मेलनं भारतस्य वार्ताभिकरणार्थं मनोरंजन उद्योगस्य उज्ज्वल भविष्यार्थं च महत्वपूर्णं वर्तते। कार्यक्रमं संबोधयन् सूचना प्रसारण मंत्री अश्विनी वैष्णवः अवादीत् यत् वेब्स इति सम्मेलनं भारतस्य मनोरंजन उद्योगस्य विकासाय महत्वपूर्णं भविष्यति। भारतीय सेनया लद्दाखे कारगिल विजय दिवसस्य रजत जयन्त्याः पूर्वं कारगिल हेलीपैड इति उदग्रयान निलये स्वीयं सैन्यबलं ज्ञास्यन्तु नाम्ना अस्त्रोपकरणानां प्रदर्शनी आयोजिता। अत्रावसरे सैन्यबलानां अधिकारिणः विद्यालयानां महाविद्यालयानां च एनसीसी प्रतिभागिनः अन्ये जनाः च उपस्थिताः अभवन्। इंडोनेशियायां जावा नगरे अद्य प्रातः दुरापादितायां बसयान दुर्घटनायां 6 जनाः मृत्युमुपगताः, 14 जनाश्च व्रणिताः। स्थानीय वार्ताभिकरणेन उक्तं यत् चालकाय निद्राकारणेन दुर्घटना अभवत्। दुर्घटना समये बसयाने 22 यात्रिणः आसन्। ऋतु विज्ञान विभागेन आगामि 5 दिनेषु गोवा मध्य महाराष्ट्र गुजरात केरल दक्षिणांतरिक कर्नाटक च मूसलाधार वृष्टेः अनुमानं प्रकटितम्। आगामि दिनचतुष्टये च तेलंगाना मध्यप्रदेश विदर्भ छत्तीसगढ़ेषु प्रबल वर्षा भवितुं शक्यते। सममेव ऋतु विज्ञान कार्यालयेन तटीयांध्र प्रदेशे पूर्वीय उत्तर प्रदेशे च प्रचंड वर्षायाः भविष्यवाणी कृता। नेपाले त्रिशूल नद्यां तरण रक्षकैः सैन्यबलानां आरक्षिबलानां च दलेन दुर्घटनास्थले द्वितीय दिवसेपि अन्वीक्षणाभियानं प्रवर्तितम्। अत्र 60 यात्रिणां बसयानद्वयं त्रिशूल नद्यां निपतितौ। लुप्तजनानां परिवारजनाः प्रभावि उपकरणानां माध्यमेन अन्वीक्षणाभियानस्य अभियाचनां कृतवन्तः। गतदिने सिमलताले भूस्खलन प्रकरणात् बसयानद्वयं त्रिशूल नद्यां निपतितौ। एकं बसयानं काठमाण्डूतः गौरस्थलं प्रति गच्छति स्म, द्वितीय बसयानं च वीरगंजतः काठमाण्डुनगरं गच्छति स्म। लंदन नगरे विंबलडन टेनिस प्रतियोगितायाः महिला एकल अंतिम चक्रे अद्य सायंकाले जस्मिन पाउलिनी इत्यस्य स्पर्धा बारबोरा क्रेजिकोवया इत्यनया सह भविष्यति। भारत जिम्बाब्वे दलयोः मध्ये अनुवर्तमानायाः 20-20 क्रिकेट श्रृंखलाया चतुर्था स्पर्धा अद्य हरारे नगरे प्रवर्तते। इति वार्ताः।